अखण्डमण्डलाकारम् व्याप्तं येन चराचरम् तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। सर्वश्रुतिशिरोरत्ना विराजितपदाम्बुजः वेदान्ताम्बुजसूर्यो यस् तस्मै श्रीगुरवे नमः। यस्य स्मरणमात्रेण ज्ञानम् उत्पद्यते स्वयम् य एव सर्वसम्प्राप्तिः तस्मै श्रीगुरवे नमः। चैतन्यम् शाश्वतम् शान्तम् व्योमातीतम् निरञ्जनम् नादबिन्दुकलातीतम् तस्मै श्रीगुरवे नमः। स्थावरम् जङ्गमम् चैव तथा चैव चराचरम् व्याप्तम् येन जगत् सर्वम् तस्मै श्रीगुरवे नमः। ज्ञानशक्ति समारूढ तत्त्वमाला विभूषितः भुक्तिमुक्ति प्रदाताय तस्मै श्रीगुरवे नमः। अनेक जन्म सम्प्राप्त सर्वकर्म विदाहिने स्वात्मज्ञान प्रभावेण तस्मै श्रीगुरवे नमः। न गुरोरधिकं तत्त्वम् न गुरोरधिकं तपः तत्त्वज्ञानात् परं नास्ति तस्मै श्रीगुरवे नमः। मन्नाथ श्रीजगन्नाथो मद्गुरुस्त्रीजगद्गुरुः महात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। ध्यानमूलं गुरोर्मूर्तिः पूजामूलं गुरोः पदम् मन्त्रमूलं गुरोर्वाक्यम् मोक्षमूलं गुरोः कृपा। गुरुरादिरनादिश्च गुरुः परमदैवतम् गुरुः परतरं नास्ति तस्मै श्रीगुरवे नमः। सप्तसागरपर्यन्त तीर्थस्नानादिकं फलम् गुरोरङ्घ्रीपयो बिन्दु सहस्रांशेन दुर्लभम्। हरौ रुष्टे गुरुस्त्राता गुरोः रुष्टे न कश्चन तस्मात् सर्वप्रयत्नेन श्रीगुरुं शरणं व्रजेत् गुरुरेव जगत्सर्वम्।